चेतनं ब्रह्म निर्मूल्य अपरप्रयोज्यत्वेन ईश्वरं कारणं भवेत् अस्ति। ईश्वरः परप्रयोज्यः न इत्युक्तौ परप्रयुक्तः सृष्टिं न करोति इत्यभिप्रायः। अदृष्टप्रयुक्तः नाम प्राण्यदृष्टप्रयुक्तः एव तदस्तु, परन्तु तावता स्वातन्त्र्यहानिर्नास्ति, स्वातन्त्र्यहानिस्तु नास्ति। कुलालस्यापि दण्डचक्रादिकम् अपेक्ष्य घटं कुर्वतः स्वातन्त्र्यं नास्ति इति न, स्वातन्त्र्यमस्ति खलु, तावदेव। आम् आम् तथैव। इदानीम् अग्रे यदत्र यल्लक्षणं ब्रह्म कारणत्वेन विज्ञातं तल्लक्षणमेव अन्यत्रापि विज्ञायते सदेव सौम्येदमग्र आसीत् एकमेव अद्वितीयं तदैक्षत बहुस्यां प्रजायेति तत्तेजोसृजत इति तथा आत्मा वा इदम् एक एव अग्र आसीत् नान्यत् किञ्चन मिषत् स ऐक्षत लोकान्नुसृजै इति च। एवं जातीयकस्य कारणस्वरूपनिरूपणपरस्य वाक्यजातस्य प्रतिवेदान्तम् अविगीतार्थत्वात्। कारणत्वं कस्य इत्यत्र विवादो नास्ति। कार्यविषयं तु विगानं दृश्यते। भवदुक्तरीत्या कार्यविषयं विगानं, कार्यविषयं नाम कार्याणाम् उत्पत्तौ क्रमादिविषयकं विगानं दृश्यते। भवदुक्तरीत्या अस्ति, पूर्वपक्षिणा यथा प्रदर्शितं तथा कार्यविषये विगानं दृश्यते। अविरुद्धार्थत्वात् इति न, एवम् अविरुद्धार्थत्वात्। कार्यविषयं तु विगानं दृश्यते। क्वचित् आकाशादिका सृष्टिः, क्वचित् तेज आदिका इत्येवं जातीयकं। न च कार्यविषयेण विगानेन कारणमपि ब्रह्म सर्ववेदान्तेषु अविगीतम् अधिगम्यमानम् अविवक्षितं भवितुमर्हति इति एवं वक्तुं न शक्यते। तत्र पूर्वपक्षिणा तथा आलोचितं, कार्यविषयकं विगानमस्ति तर्हि तन्निरूपितकारणत्वमपि विगीतं भवति इति मत्वा तथा उक्तं। परन्तु कारणविषये विगानं नास्ति, एकरूपता एव दृश्यते। कार्यविषये विगानं तर्हि कथम् आलोचनीयम् इति अग्रे उच्यते। न च कार्यविषयेण विगानेन कारणमपि ब्रह्म सर्ववेदान्तेषु अविगीतम् अधिगम्यमानम् अविवक्षितं भवितुमर्हति शक्यते वक्तुं, भवितुम् अर्हति इति शक्यते वक्तुम् अतिप्रसङ्गात्। समाधास्यति च आचार्यः कार्यविषयमपि विगानं न वियदश्रुतेः इत्यारभ्य द्वितीयाध्याये तृतीयपादमारभ्य कार्यविषये विगानं नाम क्रमविषये यः परस्परविरोधः स च अग्रे परिहरिष्यते। भवेदपि तत्र अन्यत्र विगानं दृष्ट्वा अन्यत्रापि विगानम् आरोप्यते चेत् अतिप्रसङ्गो भवति इति। भवेदपि कार्यस्य विगीतत्वम् अप्रतिपाद्यत्वात्। कार्यस्य तु विगीतत्वं परिहरिष्यते वस्तुगत्या, अथवा भवतु कार्यविषये विगानं। तत्र कार्याणाम् उत्पत्तौ क्रमविषये यद् विगानमस्ति तत् न परिहर्तव्यमिति आशयो न, तत् परिहर्तुं शक्यते। अतः व्यावहारिकः कश्चन क्रमः निर्णेतव्यः। तत् निर्णयमुखेन न्यायाः केचन वक्तव्याः। एतदर्थम् अधिकरणानि भवन्ति, परन्तु कार्याणां सृष्टिप्रतिपादकवाक्यानां कारणविषये विगानं नास्ति चेदपि सृष्टिस्तु अन्यथा उच्यमाना मिथ्यात्वं ग्राहयति, मिथ्यात्वग्राहिका तात्पर्यग्राहिका भवति, तदुच्यते। तत्र तात्पर्याभावात् इति तदुच्यते। भवेदपि कार्यस्य विगीतत्वम् अप्रतिपाद्यत्वात्, तात्पर्येण अप्रतिपाद्यत्वात् इत्यर्थः। तात्पर्येण अप्रतिपाद्यत्वात् न ह्ययं सृष्ट्यादिप्रपञ्चः प्रतिपिपादैषितः
परमतात्पर्यविषयतया प्रतिपादयिषितो नास्ति तत्र एकविज्ञानेन सर्वविज्ञानप्रतिज्ञोपपादनाय उच्यते तावदेव तत्तु मुख्यं प्रतिपाद्यं नास्ति कुतः एवं न हि तत् प्रतिबद्धः कश्चित् पुरुषार्थो श्रूयते दृश्यते श्रूयते वा न च कल्पयितुं शक्यते इति अस्य अर्थः कः न हि तत् प्रतिबद्धः कश्चित् पुरुषार्थः सम्बद्धः इत्यर्थः प्रतिबद्धः इति सम्बद्धः इत्यर्थे प्राचीनग्रन्थेषु प्रयुज्यते न हि तत्सम्बद्धः सृष्टिसम्बद्धः कश्चित् पुरुषार्थो दृश्यते श्रूयते वा इत्युक्ते उपनिषत्सु तन्न विवक्षितमस्ति सृष्टिक्रमं ज्ञात्वा किञ्चित् साक्षात् फलं किमपि साक्षात् तेन किञ्चित् प्राप्तव्यः पुरुषार्थो नास्ति न हि तत् प्रतिबद्धः कश्चित् पुरुषार्थः सृष्टिप्रतिबद्धः सृष्टिसम्बद्धः कश्चित् पुरुषार्थो दृश्यते श्रूयते वा न च कल्पयितुं शक्यते उपक्रमोपसंहाराभ्यां तत्र ब्रह्मविषयैर्वाक्यैः साकम् एकवाक्यतायाः गम्यमानत्वात् ब्रह्मप्रतिपादनसन्दर्भे एव सृष्टिः प्रतिपाद्यते केवलं सृष्टिः प्रतिपाद्यते ब्रह्म तु न प्रतिपाद्यते इति कोऽपि सन्दर्भो नास्ति तर्हि ब्रह्मणः अद्वितीयत्वं निरूपयितुं अभिन्ननिमित्तोपादानकारणत्वं वक्तव्यं तदर्थं सृष्टिः प्रतिपाद्यते इदम् अयमेव अध्यारोपापवादन्यायेन इति उच्यते खलु आम् तत्रैव प्रतिपाद्यते अन्यत्र नास्ति तत्र सृष्टिप्रतिपादनम् इति सृष्टिवाक्यम् इति नास्ति एव ये ब्रह्मप्रकरणे एव अस्ति तत्र तु इदमेव अभिन्ननिमित्तोपादानकारणत्वम् उक्त्वा अद्वितीयत्वम् व्यवस्थापनीयमस्ति एतदर्थं सृष्टिरुच्यते इत्येव उपक्रमोपसंहाराभ्यां तत्र ब्रह्मविषयैर्वाक्यैः साकम् एकवाक्यतायाः केषां सृष्टिप्रतिपादकवाक्यानाम् एकवाक्यतायाः गम्यमानत्वात् तर्हि यदा एकवाक्यता प्रतीयते तद्विरोधी कोऽपि अर्थो न वक्तव्यः दर्शयति च सृष्ट्यादिप्रपञ्चस्य ब्रह्मप्रतिपत्त्यर्थताम् केवलं सृष्टिं प्रतिपादयति इत्येव न सृष्टिं प्रतिपाद्य उपनिषत् किं करोति ब्रह्मप्रतिपत्त्यर्थमिदम् उक्तम् इति च वदति अन्येन सौम्यशृङ्गेन अपोमूलमन्विच्छ अद्भिस्सौम्यशृङ्गेन तेजोमूलमन्विच्छ तेजसा सौम्यशृङ्गेन सन्मूलमन्विच्छ सत्तत्वं ज्ञातव्यं कार्येण कारणं ज्ञातव्यमित्येवं परमकारणं ज्ञातव्यम् इत्येतदर्थम् उच्यते इत्यपि वदति मृदादिदृष्टान्तैश्च कार्यस्य कारणेन अभेदं वदितुं सृष्ट्यादिप्रपञ्चः श्राव्यते इति गम्यते तर्हि मृदादिदृष्टान्तैश्च यथा सौम्य एकेन मृत्पिण्डेन इत्यादि दृष्टान्तैश्च किम् अवगम्यते कार्यस्य कारणेन अभेदं वदितुं सृष्ट्यादिप्रपञ्चः श्राव्यते इत्येव तदवगम्यते तथा च सम्प्रदायविदो वदन्ति न वक्तुं वदितुं भयं भवति वचपरिभाषणे इति धातोः वक्तुं वदधातोः किं वदधातोः वदितुमित्येव धातुभेदेन तथा च सम्प्रदायविदो वदन्ति सम्प्रदायविदः एते गौडपादाचार्याः सम्प्रदायविदः इत्युक्ते गौडपादाचार्याः इति मृल्लोहविस्फुलिङ्गाद्यैः सृष्टिर्या चोदितान्यथा उपायस्सोऽवताराय नास्ति भेदः कथञ्चन इति माण्डूक्यकारिका मृल्लोहविस्फुलिङ्गाद्यैः सृष्टिर्या चोदिता अन्यथा अन्यथा इत्युक्ते अन्यथा चोदिता प्रकारान्तरेण बहुत्र कीर्तिता वर्तते सृष्टिः सा सृष्टिः उपायस्सोऽवताराय नास्ति भेदः कथञ्चन अद्वितीयत्वस्य अवताराय इत्यर्थः ब्रह्मणि भेदः कथञ्चन नास्ति किञ्चित् प्रयुक्तोपि नास्ति सन्न इति प्रतीतिसाक्षिकभेदस्तु कुत्रापि न वक्तुं शक्यते एतेन सर्वात्मकत्वं व्यवस्थाप्य अद्वितीयत्वं वक्तुं सर्वात्मकत्वव्यवस्थापनमात्रेण अद्वितीयत्वं न लभ्यते सर्वात्मकत्वं व्यवस्थाप्य अनन्तरं निषेधश्च कर्तव्यः तदा द्वितीयत्वेन प्रतीयमानं मिथ्या इति लभ्यते इत्येवं
उपायस्वोऽवताराय इत्यस्ति। एवञ्च सृष्टिप्रतिपादनेन फलं नास्ति इत्युक्ते कोऽर्थः? फलरूपं तात्पर्यलिङ्गं तत्र नास्ति। फलवत्वं सृष्टिं ज्ञात्वा किञ्चित् साक्षात् फलं किञ्चित् नोच्यते। ब्रह्मणः अद्वितीयप्रतिपत्तिरेव फलं, तर्हि अद्वितीयं ब्रह्म ज्ञात्वा फलमुच्यते, तत् तावदेव। तथा च किं भवति? फलवत्सन्निधौ अफलं तदङ्गम् इति न्यायः। फलवत्सन्निधौ पठितं, फलवतः दर्शपूर्णमासयोः फलवतोः सन्निधौ पठितं प्रयाजादिकम् अफलं तदङ्गम् उच्यते खलु। तद्वत् अत्र अद्वितीयं ब्रह्म सफलं। कुतः? अद्वितीयं ब्रह्म ज्ञात्वा मोक्षः उक्तः अविद्यानिवृत्तिद्वारा। तत्सन्निधौ पठितं सृष्ट्यादिकम् अफलं, तर्हि किं भवति? तदङ्गम् इति ज्ञायते। अद्वितीयत्वप्रतिपत्त्यर्थम् उपकारकं। तत्र पूर्वमीमांसायाम् उच्यमानः अङ्गाङ्गिभावः अत्र नास्ति, उपकारकम् इत्यर्थे अङ्गम् इति ज्ञायते। ब्रह्मप्रतिपत्तिप्रतिबद्धं च फलं श्रूयते। ब्रह्मप्रतिपत्तेः फलमस्ति वा? तदस्ति, श्रूयते। ब्रह्मविदाप्नोति परं तरति शोकमात्मविद इत्यादिना श्रूयते। तमेव विदित्वा अतिमृत्युमेति इति च। प्रत्यक्षावगमं च इदं फलं तत्त्वमसि इति असंसार्यात्मत्वप्रतिपत्तौ सत्यां संसार्यात्मत्वव्यावृत्ते। प्रत्यक्षावगमं च इदं फलम् इत्युक्ते यस्य आत्मसाक्षात्कारो जातः तस्य प्रत्यक्षेण अवगन्तुं शक्यते, तथा अभिप्रायो नास्ति। अत्र साक्षादेव उच्यते खलु इति तत्त्वमसि इति असंसार्य आत्मत्वप्रतिपत्तौ सत्यां। तथा मास्तु, तर्हि मया पूर्वोक्तरीत्या तदेव भवतु। असंसार्य आत्मत्वप्रतिपत्तौ इत्यस्ति, द्वेधा योजयितुं शक्यते। असंसार्य आत्मत्वमेव, परन्तु इदं वाक्यं तदर्थं न शक्यते। अन्यानि कानिचित् वाक्यानि भवन्ति। असंसार्य आत्मत्वं प्रतिपद्यते चेत् संसार यथा यत्र त्वस्य सर्वमात्मैवाभूत् तत् केन कं पश्येत् इत्यादि वाक्यानि असंसार्य आत्मत्वे प्रतिपन्ने सति सर्वोपि सांसारिकव्यवहारो निवर्तते इति साक्षात् वदति। तदपि वदति, परन्तु इदं तथा न। अत्र प्रत्यक्षतः अवगन्तुं शक्यते इत्येव मुक्तेन। असंसार्य आत्मत्वप्रतिपत्तौ सत्यां संसार्य आत्मत्वं व्यावर्तते इति प्रत्यक्षतः अवगन्तुं शक्यं फलं, येन तथा सा स्थितिः प्राप्ता तेन। यत् पुनः कारणविषयं विगानं दर्शितम्। अत्र एकः विषयः वक्तव्यः। इदानीं कार्यविषये यद् विगानं परस्परविरुद्धकथनं तत् किं करोति इत्युक्तं तत्र तात्पर्याभावं सूचयति। तेन जगन्मिथ्यात्वे तात्पर्यं गमयति। सृष्टिस्तु मिथ्या इति, तत्र मिथ्यात्वे तात्पर्यं गमयति। यदि मिथ्यात्वं न स्यात् तर्हि एकरूपेण वक्तव्यम्। अतः अत्र आग्रहाभावं सूचयन्ती श्रुतिः मिथ्यात्वे तात्पर्यं गमयति इत्युक्तम्। इदानीं मृल्लोहविस्फुलिङ्गादि इत्यनेन मिथ्यात्वे नाम एकमेव अद्वितीयम् इति श्रुत्यर्थे तात्पर्यं गमयति इत्युक्तम्। एवं चेत् इदानीं द्वितीयाध्याये तस्य क्रमविषयस्य विगानस्य परिहारो न कर्तव्यः। परिहारो यदि क्रियते तर्हि अत्र मिथ्यात्वे तात्पर्यग्राहकत्वं नष्टं खलु। यदि क्रमः सम्यक् वर्तते इति यदा निश्चीयते तर्हि मिथ्यात्वतात्पर्यग्राहकता नष्टा इति स्यात्। तर्हि किं वक्तव्यम् इति चेत् एकम् अनेन उक्तं समाधानं यथा तत्र किं न्यायव्युत्पादनार्थं केवलं परिहारः क्रियते। क्रमविषये विगानं तु इष्टमेव, तथापि न्यायव्युत्पादनार्थं तत्र तानि अधिकरणानि प्रवर्तन्ते इति एकं समाधानम्। अपरं वा समाधानम् इदं क्रमविषये विगानम् अस्तु इति न,
क्रमविषये विगानं परिहर्तुं शक्यमेव तत्र अवान्तरतात्पर्यं वर्तते व्यावहारिकः खलु अयं क्रमः तर्हि तत्र कश्चन किञ्चित् अवान्तरतात्पर्यं कल्पयितुं शक्यते तात्पर्यमेव नास्ति इति न तर्हि तात्पर्यमस्ति इति यदा गम्यते तर्हि तात्पर्यानुसारेण यदि तात्पर्यं सर्वथा नास्ति तर्हि क्रमचिन्ता न कर्तव्या इत्येव भवति अतः किञ्चित् अवान्तरं तात्पर्यं कल्पयामः तेन च क्रमोपि चिन्तनीयः भवति नियतः कश्चन क्रमः आकाशात् वायुः वायोरग्निः इत्येवं कश्चित् क्रमः निर्धारणीयः एव प्रातिभासिकं नास्ति किल इदम् इति रीत्या तत्र क्रमचर्चा क्रियते इति एतावता मिथ्यात्वे तात्पर्यग्राहकता नष्टा इति न मिथ्यात्वे तात्पर्यग्राहकत्वाय अन्यथा कथनं पर्याप्तम् अवगतं वा यद्यपि परिहर्तुं शक्यः अयं क्रमः विगानविरोधः तथापि परिहर्तुं शक्यत्वेपि अन्यथा कथनम् इति वर्तते खलु तत् परिहर्तुं न शक्यते इति न तत् कथनमात्रं तात्पर्यग्राहकं तत् कथनं तु अस्ति मया उच्यमानम् अवगम्यते खलु सत्यं तदेव एवं सत्यं तदेव मिथ्यात्वसूचनाय अन्यथा कथनं पर्याप्तं भवदुक्तरीत्या क्रमेण वक्तुं शक्यते खलु सर्वत्र एकरूपेण वक्तुं शक्यते इति स्थितावपि किमर्थं श्रुतिः अन्यथा वदति इति तु अन्यथा कथनं व्यर्थं सत् आम् सत्यम् इत्युक्ते तत् मिथ्यात्वसूचनाय इति एवञ्च अन्यथा कथनस्य मिथ्यात्वसूचकत्वम् एतावता अन्यथा वर्तते इति न व्यावहारिकः कश्चित् क्रमः अस्ति एव इति अभिप्रेत्य सूत्रकारः तत्र क्रमविरोधं परिहरिष्यति एवम् अग्रे गच्छामः इदानीं कारणविषयं विगानं नास्ति इति न तदपि अस्ति किल इति पृष्टं क्वचित् असत्पूर्विका सृष्टिः क्वचित् स्वयमेव सृष्टिः इत्यादिकम् उच्यते तर्हि तत् कथं परिहर्तव्यम् इति अग्रे यत् पुनः कारणविषयं विगानं दर्शितम् असद्वा इदमग्र आसीत् इत्यादि तत् परिहर्तव्यम् अत्र उच्यते समाकर्षात् एकमेव सूत्रम् असद्वा इदमग्र आसीत् तत्रैव परिहर्तव्यम् असद्वा इदमग्र आसीत् इति न अत्र असत् निरात्मकं कारणत्वेन श्राव्यते अत्र असत् इति पदेन निरात्मकं नाम निस्वरूपं शशशृङ्गम् इति यथा अस्ति तथा अर्थो न अत्र असत् शब्दस्य यतः असन्नेव स भवति असत् ब्रह्मेति वेद चेत् इत्यत्र अस्ति ब्रह्मेति चेत् वेद सन्तमेनं ततो विदुः इत्यसत् असद्वाद अपवादेन अस्तित्वलक्षणं ब्रह्म अन्नमयादिकोशपरम्परया प्रत्यगात्मानं निर्धार्य सोकामयत इति तमेव प्रकृतं समागृह्य सप्रपञ्चां सृष्टिं तस्मात् श्रावयित्वा तत् सत्यमित्याचक्षते इति च उपसंहृत्य तदप्येष श्लोको भवति इति तस्मिन्नेव प्रकृते अर्थे श्लोकम् इमम् उदाहरति असद्वा इदमग्र आसीत् इति तर्हि असद्वादस्य अत्र प्रसक्तिरेव नास्ति इति एवं खलु वाक्यं स्पष्टमस्ति पुनः पश्यतु पठित्वा तैत्तिरीयसन्दर्भः उक्तः तावदेव निन्दापि श्रूयते असन्नेव स भवति असद्ब्रह्मेति वेद चेत् इत्यत्र तैत्तिरीये असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेत् वेद इत्यादिना स्तुतिनिन्दादिपूर्वकम् असद्वादस्य निन्दा सद्वादस्य स्तुतिः एतदुभयं कृत्वा इति असद्वाद अपवादेन अस्तित्वलक्षणं ब्रह्म अन्नमयादिकोशपरम्परया प्रत्यगात्मानं निर्धार्य कथमस्ति पश्यतु अस्तित्वलक्षणं ब्रह्म अन्नमयादिकोशपरम्परया प्रत्यगात्मानं निर्धार्य अस्य अर्थः कः ब्रह्मैव प्रत्यगात्मा इति प्रत्यगात्मा भिन्नं ब्रह्म निर्धार्य सोकामयत इति तमेव प्रकृतं समागृह्य
ब्रह्म समाकृष्य सप्रपञ्चां सृष्टिं तस्मात् श्रावयित्वा तस्य ब्रह्मणसकाशात् श्रावयित्वा तत् सत्यमित्याचक्षते इति च उपसंहृत्य तदप्येष श्लोको भवति इति उक्त्वा यदा असद्वा इति उच्यते चेत् इदानीम् असत्शब्दस्य तुच्छम् इत्यर्थः नैव वक्तुं शक्यते तदेव तर्हि तस्मिन्नेव प्रकृते अर्थे श्लोकमिमम् उदाहरति असद्वा इदमग्र आसीत् न हि तु असत् निरात्मकं यदि तु सत्यं यदि तु असत् निरात्मकम् अस्मिन् श्लोके अभिप्रययेत ततः अन्यसमाकर्षणे अन्यस्य उदाहरणात् असम्बद्धं वाक्यम् आपद्येत समाकर्षात् इति खलु सूत्रम् सद्भूतं ब्रह्मैव इदानीं समाकृष्यते अत्र सद्भूतं ब्रह्म समाकृष्य अन्यत् किञ्चित् उच्यते इत्युक्ते वाक्यभेदो भवति असम्बद्धप्रलापः स्यात् सत्यं तदेव समाकृष्य गृहीत्वा एवम् असम्बद्धं स्यात् तदेव तस्मात् नामरूप अव्याकृतवस्तुविषयः नामरूपव्याकृतवस्तुविषयः प्रायेण एवं सच्छब्दः मया इदम् असच्छब्दविषये उच्यते इति मत्वा पठितम् असत्पदेन इदानीं नामरूपाभ्याम् अव्याकृतं ब्रह्म उच्यते सत्पदेन तु नामरूपाभ्यां व्याकृतम् उच्यते इति भेदः कर्तुं शक्यते तथा च असत्पदप्रयोगे कोऽपि विरोधो नास्ति तस्मात् नामरूपव्याकृतवस्तुविषयः प्रायेण सच्छब्दप्रसिद्धः इति प्रायेण सच्छब्दः नामरूपवस्तु व्याकृतवस्तुविषयम् एव सद् इत्यनेन सद् इति लोके सामान्यतः सच्छब्दस्य शक्तिस्तथैव खलु अस्ति इति नामरूपाभ्यां व्याकृतं किञ्चित् प्रदर्श्य खलु अयम् अस्ति वयम् अस्ति इति वदामः सद् धातोः प्रयोगस्तथैव भवति इति कृत्वा असच्छब्दस्तु तद् विपरीतं वक्ति तर्हि नामरूपाभ्याम् अव्याकृतम् असच्छब्देन उच्यते इति वक्तुं शक्यते तद्व्याकरणाभावम् अभावापेक्षया प्रागुत्पत्तेः सदेव ब्रह्म असदिति उपचर्यते ब्रह्म इदानीं ब्रह्मण एव नामरूपादिव्याकरणेन जगद्भावः एवं खलु ब्रह्मण एव स्वस्यैव नामरूपव्याकरणेन जगद्भावः तर्हि जगद्भावः यदा नामरूपव्याकरणं न जातं ततः पूर्वं ब्रह्मैव असदित्युच्यते एवं शब्दप्रयोगः सम्भवति इदं तैत्तिरीयसन्दर्भे निरूपणं जातम् इतः परं छान्दोग्ये एष इव असदेवेदमग्र आसीत् इत्यत्रापि योजना तत्रापि एवमेव योजनीयं तत् सदा आसीत् इति समाकर्षणात् तत्रापि एवमेव अस्ति असदेवेदमग्र आसीत् इति यदुक्तं तत् सदा आसीत् न तदा निरात्मकत्वं वारयितुम् इदमुच्यते असदासीत् इति यदुक्तम् असत्शब्देन यदुक्तं तत् असत् इत्युक्ते निरात्मकमासीत् इति अर्थो न किन्तु सदा आसीत् इति श्रुतिरेव स्वयं वदति इत्येवं समाकर्षणम् अत्राप्यस्ति समाकर्षाद् इत्यस्यैव सूत्रस्य योजनम् अत्यन्ताभावाभ्युपगमे हि तत् सदा आसीत् इति किं समाकर्ष्येत असच्छब्देन अत्यन्ताभावः निरात्मकं किञ्चित् वस्तु यदि उच्येत तर्हि तदिति किं सदा आसीत् इत्यत्र तच्छब्देन किं परामृश्येत तद्धैके आहुरसदेवेदमग्र आसीत् इत्यत्रापि न श्रुत्यन्तराभिप्रायेण अयम् एकीयमतोपन्यासः क्रियायामिव वस्तुनि विकल्पस्य असम्भवात् अत्रापि तद्धैके आहुरसदेवेदमग्र आसीत् इत्यत्रापि केषाञ्चिन्मतम् उपन्यस्यते इति तु नास्ति कुतः क्रियायाम् इव वस्तुनि विकल्पो न सम्भवति केषाञ्चित् मते असदेव कारणम् अन्येषां मते
आम् तदेव श्रुत्यन्तराभिप्रायेण एवम् अत एव उच्यते केषाञ्चित् इत्युक्ते केषाञ्चित् पुरुषाणाम् इति न श्रुत्यन्तराभिप्रायेण इति श्रुत्यन्तरे तु असदेव कारणम् अस्यां श्रुतौ सदेव कारणम् इत्येवं रूपेण वाक्यार्थो न निर्धारणीयः यतः श्रुतेः अस्मिन् विषये भिन्नाभिप्रायः इति वस्तुनि विकल्पो न वक्तुं शक्यते श्रुत्यन्तराभिप्रायेण एकीयमतं नाम एकेषां शाखिनां मतं तदपि अस्तु विकल्पेन इदमपि अस्तु एवं वस्तुनि विकल्पः कर्तुं न शक्यते यदा कर्मणि तथा क्रियते खलु तस्य मार्जारस्य प्रातः आहारः न लब्धः इति भाति मार्जारस्पर्शे किं प्रायश्चित्तं नास्ति खलु शुनकानां स्पर्शे एव अस्ति मार्जारस्पर्शे नास्ति मार्जारस्तु एवं वा मार्जारस्तु गृहजन्तुः अस्तु तस्मात् न अस्माभिः न दृष्टम् एवं तत्र अटन् आसीत् अस्तु क्रियायामिव वस्तुनि विकल्पासम्भवात् तस्मात् श्रुतिपरिगृहीत प्रत्यक्षदार्ढ्याय सत्पक्षदार्ढ्यायैव अयं मन्दमतिपरिकल्पितस्य असत्पक्षस्य असत्पक्षस्य उपन्यस्य निरासः इति द्रष्टव्यम् इत्युक्ते अत्र पक्षनिरास एव क्रियते परन्तु श्रुत्यन्तराभ्युपगतम् उच्यते इति नास्ति मन्दमतिपरिकल्पितस्य कस्यचित् पक्षस्य निरासः इति सम्भावितस्य पक्षस्य निरासः इति द्रष्टव्यम् एतदपि जातम् अनन्तरं बृहदारण्यकसन्दर्भः तद्धेदं तर्हि अव्याकृतमासीत् इत्यत्रापि बृहदारण्यके इत्यत्रापि न निरध्यक्षस्य जगतः व्याकरणं कथ्यते तद्धेदं तर्हि अव्याकृतमासीत् इदं सृष्टेः पूर्वम् इदं जगत् अव्याकृतमासीत् इत्युच्यते इदानीं निरध्यक्षस्य तत्र कश्चित् अध्यक्षो नास्ति इति न निरध्यक्षस्य जगतः स्वयमेव व्याकरणं नाम नामरूपाभ्यां निष्पादनं निरध्यक्षस्य जगतः स्वयमेव व्याकरणं नात्र उच्यते स एष इह प्रविष्टः आनखाग्रेभ्यः इति अध्यक्षस्य व्याकृतकार्यानुप्रवेशित्वेन समाकर्षात् इति स एष इह प्रविष्टः आनखाग्रेभ्यः इति परमात्मा इह आनखाग्रेभ्यः सर्वात्मना प्रविष्टः इति तु तद्धेदं स एष इह प्रविष्टः आनखाग्रेभ्यः इत्यध्यक्षस्य व्याकृतकार्यानुप्रवेशित्वेन समाकर्षात् यदा नामरूपव्याकरणं क्रियते तदानीं सः कश्चित् प्रवेष्टा श्रूयते तर्हि सः पूर्वमासीत् इति खलु वर्तते तस्य तु उत्पत्तिर्न श्रूयते अनुत्पन्नस्य कस्यचित् पदार्थस्य अनुप्रवेशः यदा वर्ण्यते तर्हि अनुत्पन्नः सः पूर्वमेव आसीत् इति गम्यते तस्मात् के सत्यं सोऽपि उत्पन्नः इति न उत्पन्नेषु पदार्थेषु कश्चित् प्रविष्टः इति उच्यते तर्हि उत्पत्तेः पूर्वं सः आसीत्
तदेव उच्यते। तर्हि सः उत्पत्तेः पूर्वं तत्रैव आसीत् इति, तर्हि तत्र स एव अध्यक्षः कल्पनीयः। नामरूपव्याकरणस्य स एव अध्यक्षः। निरध्यक्षे व्याकरणाभ्युपगमे हि अनन्तरेण प्रकृतावलम्बिना स इत्यनेन सर्वनाम्ना कः कार्यानुप्रवेशित्वेन समाकृष्येत? निरध्यक्षे व्याकरणाभ्युपगमे कश्चित् चेतनस्य आध्यक्ष्यं विना, नियन्त्रणं विना, अध्यक्षो नाम नियन्ता, तदेव खलु सभायाम् अध्यक्षः इति उच्यते। अस्मिन्नेव अर्थे अत्र प्रयोगः। चेतनेन अध्यक्षेण भवितव्यं। निरध्यक्षे व्याकरणाभ्युपगमे हि अनन्तरेण प्रकृतावलम्बिना स इत्यनेन सर्वनाम्ना सैह प्रविष्टः इत्यस्ति। अत्रापि सर्वनाम्ना समाकर्षः, समाकर्षो नाम परामर्शः इत्येव, पूर्वप्रकृतपरामर्शी तच्छब्दः सर्वत्र वर्तते इति। अत्रापि समाकर्षः दृश्यते। स इत्यनेन सर्वनाम्ना कः कार्यानुप्रवेशित्वेन समाकृष्येत? कोऽपि न समाकृष्येत, परन्तु समाकर्षः श्रूयते, तस्मात् अस्ति इति ज्ञायते। चेतनस्य च अयम् आत्मनः शरीरे अनुप्रवेशः श्रूयते। अनुप्रविष्टस्य चेतनत्वश्रवणात् चेतनस्य अयम् अनुप्रवेशः। कथम् इत्युक्ते यदा अयम् अनुप्रविष्टः तदानीम् इदं शरीरमपि चेतनं जातम् इति श्रूयते। पश्यंश्चक्षुः, शृण्वन् श्रोत्रं, मन्वानो मनः इति। एतेषां कार्यकारित्वम् आगतम् इति उच्यते अनुप्रवेशानन्तरं। तेन अनुप्रविष्टः पदार्थः चेतनः इति ज्ञायते। चक्षुः दर्शनक्रियां निर्वर्तयति, श्रोत्रं श्रवणक्रियां निर्वर्तयति। ततः पूर्वं नासीत्, जडमिव स्थितम्। इदानीं चेतनः कार्यं करोति इति अभिप्रायः। तर्हि तत् चेतनस्य अनुप्रवेशमूलकं तत् इति निर्धार्यते। अपि च यादृशम् इदम् अद्यत्वे नामरूपाभ्यां व्याक्रियमाणं जगत् साध्यक्षं व्याक्रियते, एवम् आदिसर्गेऽपि इति गम्यते। अद्यत्वे इदानीं प्रपञ्चे यत्किञ्चित् नामरूपाभ्यां व्याक्रियमाणं निष्पाद्यमानं सर्वं साध्यक्षं व्याक्रियते, एवं खलु? कश्चित् अध्यक्षः नास्ति, कुलालं विना घटसृष्टिर्न भवति इति साध्यक्षं व्याक्रियते इति कर्ता अपेक्षते। एवम् आदिसर्गेऽपि इति, एवं खलु? दृष्टानुरोधेन यदा कल्प्यते तदा आदिसर्गेऽपि एवमेव इति गम्यते। एवं सत्यं तदेव। दृष्टविपरीतकल्पनानुपपत्तेः, दृष्टविपरीतं यदि किञ्चित् कल्प्यते तर्हि दृष्टानुरोधेन कल्पनीयं, न तु विपरीतं। श्रुत्यन्तरमपि अनेन जीवेन आत्मनानुप्रविश्य नामरूपे व्याकरवाणी इति साध्यक्षामेव जगतो व्याक्रियां दर्शयति। इदमपि जातम्। इतः परम् अन्तिमस्य विषयस्य आक्षेपः समाधानं तत्र स्वयमेव व्याक्रियता इत्यस्ति। कर्मकर्तरिप्रयोगः इति स्वयमेव व्याक्रियता इत्यस्ति। तत्र व्याक्रियते इत्यपि कर्मकर्तरिलकारः सत्येव परमेश्वरे व्याकर्तरि सौकर्यमपेक्ष्य द्रष्टव्यः इति। तत्र स्वयमेव व्याक्रियते इति कर्मकर्तरिलकारः। कर्मकर्तरिलकारो नाम किं? लूयते केदारः स्वयमेव, लूयते केदारः स्वयमेव, लूयते छिद्यते केदारः क्षेत्रं, लूयते केदारः स्वयमेव इति कर्मवद्भावः अतिदिश्यते तत्र। कर्मकर्तरिप्रयोगः इत्युच्यते। इत्युक्ते केदारस्य लवनं लूयते, लवनं क्रियते इत्युच्यते खलु। लवनं कर्तुम् अन्यः कश्चित् चेतनः अपेक्षते, अन्य एव करोति, तथापि अत्यन्तम् अनायासेन करोति इति व्यञ्जनाय इत्यमुम् अर्थं व्यञ्जयितुं तत्र स्वयमेव केदारः लवनक्रियाम् अनुभवति इति वाक्यप्रयोगः वर्तते। तन्निष्ठं व्यापारम् आदाय तस्य स्वयमेव प्रवृत्तिः इति
तत्र अन्येषु कारकेषु कर्मवद्भावो नाम तत् किञ्चित् क्रियायां परिणामो न भवति इत्युक्ते वस्तुगत्या करणं तथापि कर्तृत्वम् आरोप्य वक्तुं शक्यते खलु असिना छिद्यते इति उच्यते असिना छिद्यते असिश्छिनत्ति इति भवति असिः छिनत्ति अत्रापि स्वगतं व्यापारं प्रति तस्य कर्तृत्वम् आलोच्य असिश्छिनत्ति इति व्यवह्रियते कर्मणस्तु यदा वस्तुगत्या लूयते केदारः स्वयमेव केदारः कर्म लवनक्रियायाः कर्मणः यदा कर्तृत्वं स्वक्रियां स्वव्यापारं प्रति कर्तृत्वं विवक्ष्यते तदानीं किं भवति कर्मवद्भावः क्रियायां यगादिप्रत्ययाः भवन्ति इति विधातुं कर्मवत्कर्मणा तुल्यक्रिया इत्येवं सूत्रेण कर्मकर्तरि-लकारः इति उच्यते सः आगतः पश्यन्तु असिश्छिनत्ति इत्यत्र लकारे परिवर्तनं नास्ति अत्र तु तथा न कर्मणि प्रयोगे इव लकाराः प्रयोक्तव्याः लूयते स्वयमेव इत्यपि पदं प्रयोक्तव्यमिति नास्ति केदारः लूयते केदारः लूयते स्वयमेव इति तु तात्पर्यग्राहकं स्वयमेव इति वक्तव्यं नास्ति एवं प्रयोगाः वर्तन्ते स्वयमेव इति विवक्षा अतिशयप्रदर्शनाय अन्येन इत्युक्ते विवक्षा अस्ति तदा सः केवलं कर्मणि प्रयोगः कर्मकर्तरि प्रयोगो न विवक्षानुसारेणैव निर्धारणीयम् अत एव विवक्षां सूचयितुमेव स्वयमेव इत्युच्यते केदारः स्वयमेव लूयते इति स्वयम् इति शब्दः स्वयम् इत्यादि शब्दाः प्रयुज्यन्ते विवक्षां ग्राहयितुमेव तद् मया किमर्थं तं शब्दं विनापि कर्मकर्तरिप्रयोगः इति वक्तुं शक्यते विवक्षायां सत्याम् एवञ्च किं जातम् एतादृशस्थले कर्ता चेतनो नास्ति इति न अन्या विवक्षा वर्तते अनायासेन सम्भवति इति विवक्षां गमयितुं तथा प्रयोगस्तु भवेत् तावता कर्ता नास्ति इति तु न वक्तुं शक्यते चेतने कर्तरि सिद्धे सोपि तत्रापि चेतनः कर्ता कल्प्यते एव एवम् अन्यत्र सर्वत्र दृष्टानुरोधेन यदा कल्प्यते तर्हि वृष्ट्यादिकं तु पर्वतस्य पतने निमित्तकारणमित्येव भविष्यति कर्ता चेतनकर्ता कः कोऽपि मास्तु इति तु अनीश्वरवादिनां मतम् ईश्वरवादिनां तु मतं तत्रापि ईश्वरस्तु कर्ता वर्तते सर्वजगन्नियन्ता अस्त्येव इति वैलक्षण्यं भवति तावदेव एवञ्च व्याक्रियते इत्यपि कर्मकर्तरि-लकारः सत्येव परमेश्वरे व्याकर्तरि सौकर्यमपेक्ष्य द्रष्टव्यः परमेश्वरस्य जगत्सर्जने किमपि क्लेशो नास्ति निश्वसितमेतत् चराचरम् इत्युच्यते खलु न श्रुतं वा एवमस्ति सौकर्यं परमेश्वरस्य यथा अस्माकं किञ्चित् कार्यकरणे क्लेशो वर्तते तद्वत् क्लेशमनुभूय करोति इति नास्ति इत्येतत् सूचयितुं यस्य निश्वसितं वेदाः स्मितमस्य कल्पतरुश्लोकः कश्चन वर्तते अस्तु सिद्धान्तदेशङ्ग्रहे उदाहृतः व्याक्रियते इत्यपि कर्मकर्तरि-लकारः सत्येव परमेश्वरे लोकवत्तु लीलाकैवल्यम् इति तत्तु प्रयोजनम् अनपेक्ष्य प्रवृत्तिः इत्यत्र सूत्रम् एवञ्च परमेश्वरस्तु व्याकर्ता वर्तते एव तस्मिन् व्याकर्तरि सति तस्य सौकर्यातिशयं सूचयितुं श्रुत्या एवं
उपदिष्टं तावदेव तत्र कर्ता एव नास्ति इति नाभिप्रायः यथा लूयते केदार स्वयमेव इति सत्येव पूर्णके लवितरि लविता कश्चन वर्तते सत्येव पूर्णके लवितरि इति अस्ति खलु प्रयोगः पूर्णके लवितरि इत्युक्ते तत् द्रष्टव्यम् आयुधविशेषः उच्यते इति भाति पूर्णके लवितरि इति पूर्णकशब्दस्य कः अर्थः पूर्णके द्रष्टव्यम् आयुधवान् उच्यते इति चिन्तयामि श्वः यद्वा इदानीं पक्षान्तरं कर्मण्येवैष लकारः भवतु कर्मकर्तरि लकारः इत्यपि नापेक्षते कर्मणि प्रयोगः अयं तर्हि कर्मणि प्रयोगः कृतः चेत् कर्ता नास्ति इति भवति वा श्वः अयं ग्रन्थः पाठ्यते इत्युक्ते केन इति अवश्यं कदाचित् केन इति नोच्यते केन इति तु स्पष्टं चेत् नोच्यते तावदेव केन इत्युक्ते कर्ता खलु आकाङ्क्षते तद्वत् कर्मण्येव लकारः अस्तु अर्थाक्षिप्तं कर्तारम् अपेक्ष्य द्रष्टव्यः कर्ता तु कः इति प्रसिद्धं जगत् व्याक्रियते इत्युक्ते परमात्मा एव कर्ता इति तु श्रुतिप्रसिद्धम् इति कृत्वा कुत्रचित् श्रुतौ तद् नोक्तं तावदेव एवञ्च कर्तारम् अपेक्षैव द्रष्टव्यः यथा गम्यते ग्रामः इत्युक्ते केन इत्येव दत्तेन इति अस्ति एव तस्मात् कर्तारं विना किञ्चित् क्रिया प्रवर्तते इति अभिप्रायो नास्ति अस्तु एवञ्च सृष्टौ ईषत् परस्परविरोधसम्भवेपि परस्परविरोधैव वाक्यानि उपलभ्यन्ते चेदपि वाक्यमपि तथा नास्ति यथा स्रष्टरि विगानं प्रतीयेत वाक्यस्य अत्रापि विगानं परिहर्तुं शक्यं सृष्टिविषये स्रष्टृविषये विगानस्य अवकाशः एव नास्ति यथा वाक्यमेव एकरूपं वर्तते प्रायेण सर्वत्र यत्र तु ईषत् वैलक्षण्यं प्रतीयते तत्र परिहारश्च भवति समाकर्षादित्यनेन परिहारश्च भवति तस्मात् चेतनकारणत्वावगतिः क्वापि न बाध्यते इति अधिकरणार्थः इतः परं पुनः पूर्वदेव किञ्चित् विचारः जगद्वाचित्वादित्यधिकरणं तदिदानीम् आरभ्यते चेत् न समाप्यते श्वः एव ओम